नमः श्रीदेव्यः। ॐ नमः श्रीदेव्यः। ॐ नमः श्रीदेव्यः। श्री वीतरागाय नमो नमः। श्री आदिनाथ नमः। श्री अजितनाथ नमः। श्री संभवनाथ नमः। श्री अमितनाथ नमः। श्री चंद्रप्रभु नमः। श्री पार्श्वनाथ नमः। श्री मनुष्य नमः। श्री महावीर नमः। 24 तीर्थंकर नमो नमः। विद्यमान ॐ ह्रीं नमो नियंत्रण नमो सिद्ध नमो हरिहर नमो वज्र नमो रोषशावल चतारि मंगल मंत्र मंगल सिद्ध मंगल सावंगल गिरि वणतो धमंगल चतारि लोकम जलोतम सिद्ध लोकम शावलोतम गिरि वणतो धमलोतम चतारि शरणं भवजामि रणि शरणं भवजामि सिद्धि शरणं भवजामि सावु शरणं भवजामि केवली प्रणतो धम्म शरणं भवजामि। ॐ रां ह्रीं ह्रौं अनादि मूल मंत्र गुरुमा सर्व विधान करता परमान सर्व शांति धारा करता सर्व देखने वाले करने वाले अनुमोदना करने वाले समस्त सर्व अनंत सर्व शांति कृष्ण स्वाहा। ओम नमो रति भगवते श्रीमते पार्श्वनाथ तीर्थंकर द्वादश गण पवित्र सकल ज्ञान पवित्राय सर्व वै सदोष धर्मता परमात्मा परम सुखते लोक व्याप्ताय अनंत संसार चक्रणाय अनंत दर्शनाय अनंत ज्ञानाय अनंत वीर्य अनंत सुखाय त्रिलोक वसंकराय सत्य ज्ञान धारणा परिणाम प्रवास है। श्री शांति धारा कर्ता परिवार विधान कर्ता परिवार श्री अशोक जैन परिवार से श्री सी के जैन परिवार से सिद्धार्थ जैन परिवार से विजय जैन जैन परिवार से प्रदीप जैन परिवार से कुलभूषण जैन परिवार से सुनील जैन परिवार से आजाद जैन परिवार से सारी मालवा अमित जैन परिवार से अनिल जैन परिवार सिद्धार्थ जैन परिवार विनोद जैन परिवार से संजय जैन परिवार पंकज जैन परिवार से राजीव जैन परिवार सतीश जैन परिवार से आनंद जैन परिवार से मदन मोहन जैन परिवार राजीव जैन बिट्टू सब परिवार से अंकित जैन परिवार से नरेंद्र जैन छोटीलाल सब परिवार से सौरभ जैन परिवार से संजय जैन परिवार अनंत जैन परिवार से श्लोक जैन परिवार से पार्श्व जैन परिवार से कमल कुमार जैन परिवार रक्षित जैन परिवार महेंद्र जैन परिवार से निपुण जैन परिवार से देखने वाले करने वाले अनुमोदना करने वाले पूजन विधान में बैठने वाले समस्त परिवार से श्री भातीकरण आगते अपन अस्माकं अधिकामां क्रोधं पापं विरुद्धे असवर्णीयं सर्वं सर्वेणं सर्वयं सर्वराज्यमयं सर्वचोरमयं सर्वभयं सर्वभयं सर्वाजक्रमयं सर्वमन्त्रं सर्वरोगं सर्वरोगं ओम सुदर्शन महाराज चक्र विकृति सर्व शांति कुरु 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 सर्व जनानंदम कुरु कुरु भव्यानंदम कुरु कुरु गोकुलानंदम सर्व लोकानंदम सर्व कुरु सेनानंदम कुरु कुरु लोकानंदम कुरु कुरु कृष्णानंदम कुरु कुरु यजमानंदम कुरु सर्वं गुरु अनहन पट पट पुट पुट शीघ्र शीघ्र यह शुभम से कार्य स्वस्ति रश्मि दे समस्त को सदासु चंद्र प्रभु वास कोई वाले वर्तमान सुधीर्मा ओम ह्रीं नमो ओम नमो ते भगवते पिछिनासे तो समसार दिव्य मूर्ति नमः श्री शांतिनाथाय शांतिकर सर्वरोगण सर्वक्षत्र ओम राम सर्वजन सब शांति गुरु स्वाहा। ओम ह्रीं नमो हरिहंतरण नमो सिद्धरण नमो हरिहर नमो वज्र नमो लोचक्षण ओम नमो जडाण नमो ओजडाण नमो परमोजण नमो सभोजडाण नमो अनंतोजण नमो कोटवीजण नमो बीजोजण पादण सम्यसोजण नमो भोयोजण। उजुमोदनं जीवनपर्यं पादस्वपीडं चौदस्वर अष्टक महान्मस्कोषणं विष्णुपर विजया चरण परिणाम महावास्कामिन आश्रय तत्तवण महातवण भवतवण भोरगुण भोरगुणाण नमो भोरपडाकरण भोर ब्रह्मण अमोसी पदं फिलोसी पदं जलोसी पताण बिंबोसी पताण सर्वोसी पताण मनवकीर्ण पत्रिणी काव्य किमण समो नमो समणम अखिल महावरण सिद्ध्यण नमो नमः ओम नमो भीम देवट्यमान धर्मक्षमाय संपाय नमो यान भूयन देवा देवा थांफणेवा रणंगडेवा नाहणमो सतान अपराध गुरुदुर प्रभु स्वाहा ओम नमो रते भगवते श्री शांतिनाथ शरण सद्गुरु ओम राम ह्रीं रोसी औषध श्री सर्व शांती धारा करता परवाशे विधान करता परवाशे समस्त श्री सौख्याचा प्रवास श्री प्रवास सिद्धार्थ यांचा प्रवास विजय यांचा प्रवास आहे प्रदीप यांचा प्रवास आहे कुलभूषण यांचा प्रवास आहे सुनील यांचा प्रवास आहे पादर यांचा प्रवास आहे साधी मार्ग अमित यांचा प्रवास आहे अनिल यांचा प्रवास आहे सिद्धार्थ यांचा प्रवास आहे विनोद यांचा प्रवास आहे संजय यांचा प्रवास आहे पंकज यांचा प्रवास आहे राजीव यांचा प्रवास आहे संजय यांचा प्रवास आहे आनंद यांचा प्रवास आहे मदन मोहन यांचा प्रवास आहे राजीव यांचा विट्टूचा प्रवास आहे अंकित यांचा प्रवास आहे नरेंद्र छोटेलाल यांचा प्रवास आहे सौरभ यांचा प्रवास आहे जैन प्रवास है अरहंत जैन प्रवास है श्लोक जैन प्रवास है पास जैन प्रवास है कमलपान जैन प्रवास है रचित जैन प्रवास है व्यंजन प्रवास है निकुंज जैन प्रवास है देखने वाले करने वाले अनुमोदना करने वाले पूजन विधान में बैठने वाले समस्त परिवार से श्री शांति रस्तु वास्तु जय रस्तु रस्तु दुष्ट रस्तु रस्तु पट्टी रस्तु रस्तु शांति रस्तु रस्तु नित्यमारो रस्तु रस्तु वृद्धिरस्तु रस्तु कल्याणमस्तु रस्तु वृद्धिरस्तु रस्तु ऐश्वर्यरस्तु रस्तु धनसदास्तु।